मोक्षमार्गस्य नेतारं भेतारं कर्मभूभ्रतां ज्ञातारं विश्रुतत्वानां वन्दे तद्गुणलब्धये। सम्यक दर्शन ज्ञान चारित्राणि मोक्ष मार्गः तत्वार्थ सिद्धानं सम्यक दर्शनम तन्निसर्गादधिगमाद्व जीवाजीवाशो बंध संवर निर्जरा मोक्षास्तत्वं नाम स्थापना द्रव्य भावतस्तन्यासा प्रमाण नैरधिगमा निर्देश स्वामित्व साधनाधिकरण स्थिति वेदांता सत्संख्या क्षेत्र स्पर्शन कालांतर भाव बहत्वश्च मति श्रुतावधि मनापरे केवलानि ज्ञानम तत्प्रमाणे आद्य परोक्षम प्रत्यक्ष मन्यत मति स्मृति संज्ञा चिंतन निबोध इत्यनर्थांतरम तदिंद्रियानिंद्रिय निमित्तम अवग्रहे हवाय धारणा बहु बहुविक्षिप्राणि सुतान्युक्त ध्रुवाणां क्षेत्राणाम् अर्थस्य व्यञ्जनस्यावग्रह न चक्षुरनिन्द्रियाभ्यां श्रुतं मतिपूर्वं द्वैनिक द्वादश भेदं बहुप्रत्ययो वधिर्देवनारकाणां चयोपसम निमित्तः षड्विकल्पः शेषाणां ऋजुविपुलमति मनः पर्य विशुद्ध प्रतिपादाभ्यां तद्विशेषः विशुद्धिचेतुषामि विषयेभ्यो वधि मनः पर्ययो मतिश्रुतयो निर्बन्धो द्रव्येषु सर्वपर्यायेषु रूपेषु वधे तदनन्तभागे मनः पर्ययस्य सर्वद्रव्यपर्यायेषु केवलस्य एकादीनि भाज्यानि युगपदे कस्मिन्न चतुर्भ्यः मतिश्रुतावधयो विपर्यस्य सदस्तोरविशेषाद् यद्दक्षोपलब्धेरुन्मत्वत् नैगं संग्रह व्यवहारजुसूत्र संविरूढेवं भूतानया इति तत्त्वसूत्रे मोक्षशास्त्रे पदमोऽध्याय नमो नमः। औपसमीक्षायकौ भावौ मिश्रस्य जीवस्य स्वतत्त्वमोदयक पारिणामिकौ च द्विनवाष्टादशैकविंशति त्रिभेदा यथाक्रमं सम्यक् चारित्रे ज्ञान दर्शन दान लाभ भोगोपभोग वीर्याणि च ज्ञानाज्ञान दर्शन लब्धयश्चतुस्त्री पंचभेदः सम्यक् चारित्र संयमा संयमाश्च गति कषाय लिंग मिथ्या दर्शन ज्ञाना संयता सिद्धिलेश्याश्च चतुस्त्री कैक षड्भेदः जीव भव्य भवित्वानि च उपयोगो लक्षणं सद्वैविदोश्च चतुर्भेदः संसारेणो मुक्ताश्च समनस्का मनस्कः संसारेणस्तस् स्थावरः प्रतिव्यक्तेजो वायु वनस्पतयः स्थावरः द्विन्द्रियादयस्त्रशः पंचेन्द्रियाणि द्विविधानि निर्वृत्तकरणे द्रव्येन्द्रियं लब्ध्योपयोगौ भावेन्द्रियं स्पर्शन रसन घ्राण चक्षुश्रोत्राणि स्पर्श रस गंध वर्ण शब्दास् तदर्थः श्रुतमनीन्द्रियस्य वनस्पत्यन्तानामेकं कृमिपिपीलिका भ्रमण मनुष्यादीनामेकैक वृद्ध्यानि संज्ञिनः समनस्कः विग्रहगतौ कर्मयोगः अनुश्रेणी गतिः विग्रहगतौ कर्मयोगः अनुश्रेणी गतिः अविग्रह जीवस्य विग्रहवती च संसारिणः प्राक् चतुर्भ्यः एक सम्या विग्रह एकं द्वौ त्रीन् वानाहारकः समूर्छन गर्भोपपादा जन्म सचित शीत संव्रता क्षेत्रा मिश्राश्च कस तद्योनयः जरायुजाण्डश् पोतानां गर्भः देवनारकाणा मुप्पादः शेषाणां समूर्छनम् औदारिक वैक्रियकारक तैजस कर्मणानि शरीराणि परम परम सूक्ष्मं प्रदेशतो संख्ये गुण प्राक् तैजसात् अनंत गुणे परे अप्रतिघाते अनादि संबंधे च सर्वस्य तदादीनि भाज्यानि युगपदे कस्मिन् संबंधे च सर्वस्य तदादीनि भाज्यानि युगपदे कस्मिन् चतुर्भ्यः निरूपभोगमन्त्यं गर्भसमूर्छनज माध्यम औपपादिकं वैक्रियकं लब्धि प्रत्ययं च तैजसमपि शुभम विशुद्धिमव्यघाति च हारकं प्रमत्त संयतस्येव नारक समूर्छनो नपुंसकानि न देवः शेषास्त्रिवेदः औपपादिक चर्मोत्तम देहा संख्ये वर्षायुषो नपवृक्तयः इति तत्त्वसूत्रे मोक्षशास्त्रे द्वितीय अध्याय नमो नमः। रत्न शर्करा बालुका पंकधूमतमो महातमः प्रभा भूमयो गणाम्बुवाताकाश प्रतिष्ठा सत्तादोदः तासु त्रिंशत् पंचविंशति पंचदश त्रि पंचोनैक नरक सत्सहस्राणि पंचचैव यथाक्रमं नारका नित्या सुप्तलेश्य परिणाम देह वेदना विक्रिया परस्परोदीरित दुःखः संकलिष्टा सुरोदीरित दुःखाश्च प्राक् चतुर्थ्यः तेष्वेक त्रिसप्तदश सप्तदश द्वाविंशति त्रयस्त्रिंशत् सागरोपमा
सांत्वना परा स्थिति जम्बूद्वीप लवणोदादया शुभनामानो द्वीप समुद्रः द्वैर विस्कम्बा पूर्व पूर्व परिक्षेपिणो वलयाकृत्यः तन्मध्ये मेरु नवीव्रक्तयो योजन सहस्र विस्कम्बो जम्बूद्वीपः भरत हेमवत् विदेह रम्यक हैरण्यवतैरावत वर्षः क्षुत्राणि तद्विभाजनः पूर्वापरायता हेमवन महाहेमवन निषदनील रुक्मीसा करणो वर्षधर पर्वतः हेमार्जुन तपनीय वैडूर्य रजत हेममयः मणि विचित्र पार्श्वा उपरि मूले चातुल्य विस्तारः पद्म महापद्म तिंगंच केसरी महापुंडरीक पुंडरीका हृदास तेषामुपरि प्रथमो योजन सहस्या मस तदा विस्कम्भो हृदः 10 योजनावगाः तन्मध्ये योजनं पुष्करं तद् द्विगुणा हृदा पुष्कराणि च तन्वासनो देव्याः श्रीहरिधृति कीर्ति बुद्धि लक्ष्म्याः पल्योपम स्थितिया ससमानिक परिस्थितिकाः गंगा सिंधु रोहिद्रो हिताश्या हरिधरी कांता सीता सीतोदा नारी नरकांता सुवर्ण रूपी कूला रक्ता रक्तोदा सरितस् तन्मध्यगः द्वैर पूर्वा पूर्वगः शेषास्तोपर्गः चतुर्दश नदी सहस्त्र परिवृक्ता गंगा सिंधवदयो नद्यः भरतः षण्विंशति पंचयोजन सत्विस्तारः चैकोनविंशति भागयोजनस्य तद् द्विगुणा विस्तारा वर्षधर वर्षा विदेहान्ता उत्तरा दक्षिण तुल्या वर्तैरावतयो वृद्धि ह्रासो षट् समयाभ्या मत्सर्पेण्योभ्याम ताभ्यामपरा भूमयो वस्थितः एकं द्वि त्रीणि पल्योपम स्थिति हेमवतक हारिवर्षक देवकुर्वकः तथोत्तरः विदेहेषु संख्ये कालः भरतस्य विस्कम्भो जम्बूद्वीपस्य 90 द्विधात्किखण्डे पुष्कराद्ये च प्रांग मनुष्यतोरान मनुष्यः आर्या मल्लेच्छा भरतैरावता विदेह कर्मभूमयोऽन्तर देवकुरुत्तर कुरुभ्यः नरा स्थिति परावरे त्रिपल्योपमान्त मूर्तये त्रियज्ञ योने जानां च इति तत्त्वसूत्रे मोक्षशास्त्रे तृतीय अध्याय नमूनाम् देवाश्चतुर्णिकायाः आदितस्त्रिषु पीतान्तलेश्याः दशाष्ट पंच चैव 12 विकल्पाः कल्पोपपन्नपर्यन्ताः इन्द्रसामान्यकतरायस्त्रिंश पारिषदात्म रक्षलोक पालानेक प्रकीर्ण काभियोग्य किल्वशिकाश चैकसः त्रयस्त्रिंश लोकपालवर्ज्या व्यंतर ज्योतिष्काः पूर्वयो द्विन्द्रा क्राय प्रविचारा आयसा नाद शेषः स्पर्श रूप शब्द मनः पर प्रविचारा परे प्रविचारा भवन वासनो सुरनाग विद्युत सुपराग्नि वातस्तनिदो दधि द्वित कुमारा व्यंतरा के नर किम पुरुष महोर गंधर्व यक्ष राक्षस भूत पिशाचः ज्योतिष्कः सूर्य चंद्रमा ग्रह नक्षत्र प्रकीड़क तारकाश मेरु प्रदीक्षिणा नित्य गतयो नृलोके तत्कृतः काल विभागः बहि विष्ठा वैमानिकः कल्पोपपन्नः कल्पातीताश्च उपर्युपरि सौधर्मैशान सानतकुमार महेंद्र ब्रह्म ब्रह्मोत्तलंत कापिष्ट शुक्र महाशुक्र शतार सहस्रा रेश्वानत प्राणतयो रारणा च्युतयोर नवसु ग्रेवे केशु विजय वैजयंत जयंता पराजितेषु सर्वात् सिद्धौ च स्थिति प्रभाव शुकदिति लेश्या विशुद्धिन्द्रिया वदि विषय तो अधिका गति शरीर परिग्रहाभिमानतो हीनः पीत पद्म शुक्ल लेश्यां द्वित्री शेषेषु प्राग्ग्रैवेकेभ्यः कल्पः ब्रह्मलोकालया लोकान्तिकः सरस्त्वादित्य वहनेवर्ण गर्दो ते तुषिता व्याबाधारिष्टाश्च विजयादिषु द्विचर्मः औपपादिक मनुष्येभ्यः शेषास्त्रियज्ञयोनयः स्थितिरसोरनाग सुपर्णद्वीप शेषाणां सागरोपम त्रिपल्योपम मार्दव हीनमितः सौधर्मैशानयोः सागरोपमे
अधिके सनत्कुमार महेन्द्रयो सप्त त्रिसप्त नैवैकादश त्रयोदश पञ्चदशभिरधिकानि तु आरणाच्युतया दूर्ध्व मेके नवसु ग्रीवे विजयादिषु सर्वार्थसिद्धौ च अपरापल्योपम मधिकम परतः परतः पूर्वांतरा नारगाणां च दुया 10 वर्षसहस्राणि प्रथमायां भुवनेषु व्यन्तराणां च परापल्योपम मधिकम ज्योतिष्काणां च तद्दष्ट भागरोपरा लोकान्तिकानामसटौ सागरोपमाणि सर्वेषाम् इति तत्त्वसूत्रे मुक्तशास्त्रे चतुर्थ अध्याय नमो नमः। अजीविकाया धर्माकाश पुद्गलाः द्रव्याणि जीवाश्च नित्यावस्थितानि रूपाणि रूपिणः पुद्गलाः आकाशादेकद्रव्याणि निष्क्रियाणि च असंख्येयः प्रदेशा धर्मधर्मैकजीवानाम् आकाशस्यानन्तः संख्येयाश्च पुद्गलानां नाडो लोकाकाशे वगः धर्माधर्मयो कृत्सने एक प्रदेशादिषु भाज्या पुद्गलानाम् असंख्ये भागादिषु जीवानां प्रदेशसंहार स्पर्याभ्यां प्रदीपवत् गति स्थितियो ग्रहो धर्माधर्मयो रूपकारः आकाशस्यावगः शरीरवाङ्मनः प्राणापनः पुद्गलानाः सुख दुख जीवित मरपड़ो ग्रहाश्च परस्परो ग्रहो जीवानां वर्तना परिणाम क्रिया परत्वे च कालस्य स्पर्श रसगंध वर्णवन्तः पुद्गलाः शब्दबंध सौक्ष्म स्थौल्य संस्थान भेद तमश्छाया तपोद्योत वंतश्च अड़वः स्कंदाश्च भेद संगात्वेभ्यः उत्पद्यन्ते भेदादु भेद संज्ञाताभ्यां चाक्षुषः सद्द्रव्य लक्षणम् उत्पादव्यय द्रव्य युक्तं सत् तद्भाव्ययम् नित्यम् अर्पिता नर्पिता सिद्धेः स्निग्ध रुक्षत्वाद बंधः न जंगे गुणानां गुणसाम्ये श्रद्धासानां तद्दिकादि गुणानां तु बंधे अधिको परिणामकौ च गुणपर्यये वद्य द्रव्यं कालस्य सौअन्तरसमयः द्रव्याश्रय निर्गुणा गुणः तद्भावः परिणामः इति तत्त्वसूत्रे मोक्षशास्त्रे पंचमो अध्याय नमो नमः।